संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने ईकारांत स्त्रीलिंग शब्दों के बहुवचन रूपों का अभ्यास किया। इस पाठ में अन्य विध शब्दों का भी द्वितीय विभक्ति रूपों की जानकारी प्राप्त करेंगे। नमस्कारः। पूर्वतन पाठे वयम् ईकारांत शब्दानां द्वितीय विभक्तेः एकवचन रूपाणि तथैव बहुवचन रूपाणि ज्ञातवन्तः। इदानीं तेषां पुनस्मरणं कुर्मः। यथा गौरी गौरीं बहुवचने गौरीः, द्वितीय विभक्ति बहुवचने गौरीः। एवमेव नदी शब्दः नदीं नदीः, द्रोणी पार्वती एवमेव बहूनां शब्दानाम् अभ्यासं कुर्मः। यथा नदी इति प्रथमा विभक्तौ रूपम्, नदीम् इति द्वितीया विभक्तौ एकवचने रूपम्, नदीः इति द्वितीया विभक्ति बहुवचने रूपम्। एवमेव इदानीम् अहं प्रथमा विभक्ति एकवचने पठामि, भवन्तः द्वितीया विभक्ति एकवचने बहुवचने च वदन्तु। यथा नदी वेणी महिषी कर्तरी सूची अंकनी वाणी देवी भवती कर्मकरी दूरवाणी उत्तमम्। नर्तकी लेखनी घटी इदानीं द्वितीया विभक्ति एकवचन रूपाणि स्वीकृत्य कानिचन वाक्यानि वदामः। यथा अहं द्रोणीं स्वीकरोमि, अहं नदीं गच्छामि। एतादृशवाक्यानि वदन्ति वा? वदतु। सा सूचीं स्वीकरोति। उत्तमम्। अहं नर्तकीम् आह्वयामि। उत्तमम्। अहं काशीं गच्छामि। उत्तमम्। शिक्षकः लेखनीम् आनयति। उत्तमम्। सः देहलीं पश्यति। उत्तमम्। सा वेणी रचयति। सा वेणीं रचयति। सा वेणीं रचयति। उत्तमम्। ईकारान्त शब्दानां द्वितीय विभक्ति एकवचन वाक्यानि बहु सम्यक् उक्तवन्तः, बहु उत्तमम्। इदानीं बहुवचने कथं वाक्यानि भवन्ति इति विशेष अभ्यासं कुर्मः। अत्र सा क्रीणाति मध्ये लेखन्यः अंकन्यः इत्यादि शब्दाः प्रथमा विभक्ति बहुवचने सन्ति। अहम् एतानि पठामि, भवन्तः लेखनीः अंकनीः इत्यादि द्वितीया विभक्ति बहुवचने रूपाणि पठन्ति। यथा लेखन्यः सा लेखनीः क्रीणाति। ज्ञातं वा? पुनः लेखन्यः अंकन्यः वेल्लन्यः दर्व्यः कर्तर्यः दिनदर्शिन्यः दिनदर्शिन्यः दिनदर्शिनीः। पुनः वदन्तु दिनदर्शिन्यः घट्यः
सूच्यः केशसूच्यः भवन्तः इदानीम् ईकारान्त शब्दानां द्वितीया विभक्ति बहुवचन रूपाणि उपयुज्य वाक्यानि वदन्तु। अहं नूतनकर्तरीः आनयामि। उत्तमम्। सः नगरीः दृष्टवान्। उत्तमम्। अहं घटीः पश्यामि। उत्तमम्। अहं नूतन आकाशवाणीः आनयामि। उत्तमम्। सः घटीः दृष्टवान्। उत्तमम्। राधा केशसूचीः स्वीकरोति। उत्तमम्। अहं केशसूचीः आनयामि। उत्तमम्। सः नदीः दृष्टवान्। उत्तमम्। सः कर्तरीः स्वीकरोति। बहु उत्तमम्। शिक्षकः सूचीः दृष्टवान्। उत्तमम्। सः अङ्कनीः स्वीकरोति। उत्तमम्। अहं लेखनीः आनयामि। उत्तमम्। कृष्णः लेखनीः दृष्टवान्। उत्तमम्। छात्रः टिप्पणी स्वीकरोति। टिप्पणीः स्वीकरोति। पुनः वदतु। छात्रः टिप्पणीः स्वीकरोति। उत्तमम्। अहं भगिनीः अत्र आनयामि। उत्तमम्। गोविन्दः दर्वीः स्वीकरोति। उत्तमम्। इदानीम् अकारान्त नपुंसकलिङ्ग शब्दानां द्वितीया विभक्ति रूपाणि कथं भवन्ति इति अभ्यासं कुर्मः। प्रथमा विभक्तौ जानन्ति, यथा नगरं नगराणि, धनं धनानि। विशेषः इत्युक्ते नपुंसकलिङ्ग शब्दानां द्वितीया विभक्तौ अपि प्रथमा विभक्तिवत् रूपाणि भवन्ति। जलं जलानि, द्वितीया विभक्तौ अपि जलं जलानि। रूप्यकं रूप्यकाणि प्रथमा विभक्तौ, रूप्यकं रूप्यकाणि द्वितीया विभक्तौ। समानानि भवन्ति द्वितीया विभक्तौ अपि रूपाणि। उद्यानम् उद्यानानि द्वितीया विभक्तौ, फलं ध्यानं जलं वाहनं उद्यानवनं। इदानीम् अकारान्त शब्दानां द्वितीया विभक्ति एकवचन वाक्यानि बहुवचन वाक्यानि वदामः। यथा अहं मुखं पश्यामि, अहं मुखानि पश्यामि। अहं व्यजनं चालयामि, अहं व्यजनानि चालयामि। एतादृशवाक्यानि वदन्ति वा? अहं लड्डुकं खादामि। अहं लड्डुकानि खादामि। बहु उत्तमम्। अहं मन्दिरं पश्यामि। अहं मन्दिराणि पश्यामि। उत्तमम्। अहं वस्त्रम् आनयामि। अहं वस्त्राणि आनयामि। बहु उत्तमम्। अहं पर्णम् आनयामि। अहं पर्णानि आनयामि। उत्तमम्। अहं कङ्कणं धारयामि। अहं कङ्कणानि धारयामि। उत्तमम्। अहम् आसनं स्वीकरोमि। अहम् आसनानि स्वीकरोमि। अहं चित्रं पश्यामि। अहं चित्राणि पश्यामि। अहं काव्यं लिखामि। अहं काव्यानि लिखामि। अहं पुस्तकं पठामि। अहं पुस्तकानि पठामि। उत्तमम्। अहं रूप्यकम् आनयामि। अहं रूप्यकाणि आनयामि। उत्तमम्। अहं ज्ञानं सम्पादयामि। अहं ज्ञानानि सम्पादयामि। अहम् उपनेत्रं धरामि। अहम् उपनेत्राणि धरामि। अहं काव्यं जानामि। अहं काव्यानि जानामि। अहं शास्त्रं पठामि। अहं शास्त्राणि पठामि। अहं फलं खादामि। अहं फलानि खादामि। अहं वनं गच्छामि। अहं वनानि गच्छामि। अहं वाहनं चालयामि। अहं वाहनानि चालयामि। अब आप जान गए होंगे कि अकारांत नपुंसकलिंग शब्दों का द्वितीय विभक्ति बहुवचन रूप पुस्तकानि, फलानि, वस्त्राणि ऐसे होते हैं। इनके प्रथमा विभक्ति और द्वितीय विभक्ति बहुवचन रूप तो समान होते हैं। वयम् अकारान्त पुल्लिंग शब्दानाम्, आकारान्त स्त्रीलिंग शब्दानाम्, ईकारान्त स्त्रीलिंग शब्दानां द्वितीया विभक्ति रूपाणि ज्ञातवन्तः। इदानीम् एकः मिश्राभ्यासः अस्ति, तस्य अभ्यासं कुर्मः।
मुकुन्दः एकः शिक्षकः, सः बहून् विषयान् जानाति, कांश्चन विषयान् न जानाति। इदानीं भवन्तः वदन्ति मुकुन्दः किं किं जानाति किं किं न जानाति इति वदन्तु। उदाहरणार्थं मुकुन्दः वेदान् जानाति, मुकुन्दः काव्यानि न जानाति, एवं चिह्नं दृष्ट्वा वाक्यानि वदन्तु। वदन्ति वा? आरम्भं कुर्वन्तु। मुकुन्दः वेदान् जानाति, मुकुन्दः मन्त्रान् जानाति, मुकुन्दः शब्दान् जानाति, मुकुन्दः श्लोकान् न जानाति, मुकुन्दः काव्यानि न जानाति, मुकुन्दः पद्यानि जानाति, मुकुन्दः कविताः जानाति, मुकुन्दः कथाः जानाति, मुकुन्दः विज्ञानवार्ताः न जानाति, मुकुन्दः टिप्पणीः जानाति। अन्यः एकः मिश्राभ्यासः अस्ति। इदानीं तस्य अभ्यासं कुर्मः। समीरः एकः युवकः, सः किं किम् आनीतवान् किं किं न आनीतवान् इति अत्र अस्ति। इदानीं भवन्तः वाक्यानि वदन्तु क्रमशः। समीरः स्यूतान् आनीतवान्, एवं वदन्ति वा? वदन्तु। स्यूताः। समीरः स्यूतान् आनीतवान्। कोशाः। समीरः कोशान् आनीतवान्। फलानि। समीरः फलानि न आनीतवान्। पत्राणि। समीरः पत्राणि आनीतवान्। सञ्चिकाः। समीरः सञ्चिकाः न आनीतवान्। पेटिकाः। समीरः पेटिकाः आनीतवान्। अङ्कन्यः। समीरः अङ्कन्यः न आनीतवान्। ईकारान्तशब्दः। द्वितीयाविभक्तौ अङ्कनीः न आनीतवान्। पुनः वदन्तु। अङ्कन्यः। समीरः अङ्कनीः न आनीतवान्। घट्यः। समीरः घटीः न आनीतवान्। घटीः आनीतवान्। पुनः वदन्तु। घट्यः। समीरः घटीः आनीतवान्। कूप्यः। समीरः कूपीः न आनीतवान्। सूच्यः। समीरः सूचीः न आनीतवान्। इदानीम् अन्यः एकः मिश्राभ्यासः अस्ति। तस्य अभ्यासं कुर्मः। अत्र यथा अस्ति तथा अहं पठामि, भवन्तः योग्यरीत्या परिवर्त्य पुनः वदन्तु। गोविन्दः पंडिताः दृष्टवान्। गोविन्दः पंडितान् दृष्टवान्। सः ग्रन्थाः परिशीलितवान्। सः ग्रन्थान् परिशीलितवान्। सः बालकाः ताडितवान्। सः बालकान् ताडितवान्। सः बान्धवाः सत्कृतवान्। सः बान्धवान् सत्कृतवान्। सः कार्याणि न कृतवान्। सः कार्याणि न कृतवान्। उत्तमम्। सः पत्रिकाः न पठितवान्। सः पत्रिकाः न पठितवान्। सः कथाः श्रुतवान्। सः कथाः श्रुतवान्। सः केशसूच्यः न क्रीतवान्। सः केश
न क्रीतवान् सः चिन्तनगोष्ठ्यः न गतवान् चिन्तनगोष्ठीः न गतवान् सः कादम्बर्यः पठितवान् कादम्बरीः पठितवान् इदानीं प्रथमाविभक्तौ वाक्यानि वदामः पुनः तेषां द्वितीयाविभक्ति वाक्यानि अपि वदामः यथा तत्र आसन्दाः सन्ति अहम् आसन्दान् अत्र आनयामि तत्र 12 जनाः सन्ति 6 जनान् आह्वयामि एतादृश विभिन्नानि वाक्यानि वदन्ति वा वदन्तु मम समीपे 10 लेखन्यः सन्ति 5 लेखनीः ददामि बहु उत्तमम् मम समीपे 100 कङ्कणानि सन्ति अहं 10 कङ्कणानि ददामि उत्तमम् मम पिता 12 शाटिकाः आनीतवान् अहं 6 शाटिकाः ददामि उत्तमम् पञ्चतन्त्रे बहुकथाः सन्ति अहं 5 कथाः जानामि बहु उत्तमम् ग्रन्थालये बहु ग्रन्थाः सन्ति अहं 10 ग्रन्थान् आनयामि आनयामि पुनः वदतु ग्रन्थालये बहु ग्रन्थाः सन्ति अहं 10 ग्रन्थान् आनयामि उत्तमम् संस्कृतसाहित्ये अनेक काव्यानि सन्ति अहं 3 काव्यानि जानामि उत्तमम् इदानीं वयम् एकं सुभाषितं शृणुमः यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतम् यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतम् तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः यदा यदा किञ्चिज्ञोऽहं गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीति अभवत् अवलिप्तं मम मनः यदा किञ्चित् किञ्चित् बुधजनसकाशात् अवगतम् किञ्चित् किञ्चित् बुधजनसकाशादवगतम् तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः एषः श्लोकः भर्तृहरेः अत्यन्तं प्रसिद्धः अस्ति एतस्मिन् श्लोके एकः सहृदयः स्वात्मावलोकनं करोति तदा मम गजस्यैव मदः आसीत् अहं सर्वज्ञः मम समानः कोऽपि नास्ति इति तादृशभावः आसीत् परन्तु यदा किञ्चित् किञ्चित् सज्जनानां सकाशात् सहवासात् विचारान् ज्ञातवान् तदा सत्यविचारः ज्ञातः ज्ञातस्य अपेक्षया ज्ञातव्यमेव बहु अस्ति इति ज्ञातवान् तदा ज्वरः इव मम मदः व्यपगतः एवम् अत्र सहृदयः चिन्तयति एतस्मिन् सुभाषिते विद्यायाः परिणामः
यदि एकः किञ्चित् जानाति तस्य कथं मदः भवति इति, यदा सः किञ्चित् पूर्णतया ज्ञानं सम्पादयति तदा तस्य मदः कथं व्यपगच्छति इति बहु सम्यक् वर्णितमस्ति। सुभाषित का अर्थ, जब मैं थोड़ा ही जानता था तब हाथी के जैसे गर्वित था, मैं सर्वज्ञ हूं ऐसा सोचता था। बाद में जब विद्वान लोगों के संपर्क से थोड़ा थोड़ा जान लिया तब तो मुझे ज्ञान हुआ कि मैं मूर्ख हूं। तब तो ज्वर की भांति मेरा गर्व विनष्ट हो गया। गीतगोविन्दस्य रचयिता जयदेवः जगत्प्रसिद्धः। सः एकवारं तीर्थयात्रार्थं प्रस्थितवान्। मार्गे सज्जनाः एतस्य कीर्तिं श्रुतवन्तः जनाः एतस्य सम्माननं कुर्वन्ति स्म, धनकनकादिकं यच्छन्ति स्म। एवं बहु धनं सम्पादितमिति केचन चोराः ज्ञातवन्तः। ते चिन्तितवन्तः कथञ्चित् एतस्य धनस्य चौर्यं करणीयम्। अतः ते उपायं कृतवन्तः। तेपि तीर्थयात्रिणः इव वेषं कृत्वा एतेन सह प्रस्थितवन्तः। यदा मध्ये मार्गम् अरण्यं प्राप्तं तदा चोराः एतस्य हस्तद्वयं पादद्वयं कर्तितवन्तः, एतस्य सम्पदं चोरितवन्तः। एषः एकस्मिन् कूपे पतितः। अदृष्टवशात् जलं नासीत्, परन्तु मूर्छितः एषः किञ्चित् कालानन्तरं जागरितः जातः। तदा भगवतः ध्यानम् उच्चैः आरब्धवान्। तस्मिन् समये अदृष्टवशात् गौडेश्वरः लक्ष्मणसेनः तेन मार्गेण आगतवान्। सः ध्वनिं श्रुतवान् कूपतः। तदा सेवकानां द्वारा तम् उपरि आनायितवान्। तदा तस्य मधुरव्यवहारं पाण्डित्यम् एतत् सर्वं दृष्ट्वा बहु सन्तुष्टः जातः। परन्तु जयदेवस्तु चोराणां विषये कः स्वहस्तपादादिकं कर्तितवान् इति विषये किञ्चिदपि न उक्तवान्। परन्तु सः महाराजः एतस्य सौजन्यपूर्णव्यवहारं पाण्डित्यञ्च दृष्ट्वा स्वराज्यं प्रति तं नीतवान्, तम् आस्थानपण्डितं कृतवान्। कदाचित् राजभवने उत्सवः आसीत्। तदा साधवः, कवयः, पण्डिताः, भिक्षुकाः आस्थानम् आगतवन्तः। तदा एते लुण्ठाकाः अपि आगतवन्तः आसन् पण्डितवेषेण। जयदेवः अपि तान् अभिज्ञातवान्। एते चोराः अपि जयदेवम् अभिज्ञातवन्तः। जयदेवम् अभिज्ञातवतां चोराणां प्राणाः गताः इव अभवन्। परन्तु जयदेवः बहु सज्जनः। जयदेव महाकविः उक्तवान्, महाराजा, एते मम प्राचीनसुहृदः, यदि भवान् इच्छति एतान् सत्कर्तुम् अर्हति इति। तदा महाराजः भूरि धनेन तान् सत्कृतवान्। पुनः तान् प्रेषयितुं सेवकानपि आयोजितवान्। मार्गे गमनसमये सेवकाः तान् पृष्टवन्तः, भोः, आस्थानपण्डितस्य भवतां च कः सम्बन्धः इति। तदा एते दुष्टचोराः उक्तवन्तः, भोः, वयम् अन्यस्य राज्यस्य आस्थाने आस्म। तदा भवताम् आस्थानपण्डितः अपि अत्र कर्मचारीरूपेण आसीत्। परन्तु एषः महान्तम् अपराधं कृतवान्। महाराजः कुपितः वधदण्डनं दत्तवान्। परन्तु वयम् अत्यन्तं दयया तस्य केवलं पाणिपादं कर्तितवन्तः, सजीवं त्यक्तवन्तः। परन्तु सः एव अद्य एतद् रहस्यं बहिरागच्छेदिति भीत्या सः एवम् अस्माकं सम्माननं कारयित्वा प्रेषयन् अस्ति। एवं चोराः उक्तवन्तः। एतादृशवचनानि असहमाना भूमिः एव विदीर्णा अभवत्। तस्मिन् समये चोराः तत्र पतितवन्तः, मृताश्च। एतत् सर्वं दृश्यं दृष्ट्वा सेवकाः प्रत्यागतवन्तः। महाराजं तथा जयदेवञ्च एतां कथाम् उक्तवन्तः। तदा जयदेवः अत्यन्तं खिन्नः भवति। ओहो, ते धनं प्राप्य इतः परम् असत्कार्यं त्यजन्तु इति मम इच्छा आसीत्। परन्तु दौर्भाग्यवशात् मम कारणतः एव ते प्राणान् त्यक्तवन्तः।
इतः परं वा तेषां सद्गतिः भवतु इति प्रार्थयते जयदेवः। तत्क्षणादेव जयदेवस्य कर्तितं पाणिपादं पुनः यथापूर्वम् उत्पन्नम् अभवत्। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः, नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक के लिए धन्यवाद।